स्वराट् भावकवे मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मुषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तुतिपदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते त्रिकृतिभिः टुट्टोटभिस्तर्जनात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुर्हो रसिका भूयुभावुकाः हरये नमः। नमो नमस्तेस्तु वृषभाय सात्वतां विदूरकाष्ठाय मुहुक्कुयोगिनां निरस्तसाम्याच्छयेन राधसा स्वधामनि ब्रह्मणि रंस्यते नमः। यत्कीर्तनं यत्श्रवणं यदीक्षणं यद्वन्दनं यत्स्मरणं यदर्हणं लोकस्य सत्यो विधुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः। विचक्षणाय चरणोपसादनात् संगं विदस्य उभयतोऽन्तरात्मनः विन्दन्ति हि ब्रह्मगतिं गतक्लमाः तस्मै सुभद्रश्रवसे नमो नमः। तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः हेमं न विन्दन्ति विना यदर्पणं तस्मै सुभद्रश्रवसे नमो नमः। किरातहूणान्द्रपुलिन्द्रपुल्कसा आभीरकङ्कायवना शकादयः येन्येऽपि च पापाः यदपाश्रयाश्रयात् शुध्यन्ति तस्मै प्रभविष्णवे नमः। नमो नमस्तु। इदानीं स्तोत्रं कुर्वन् वर्तते किल? शुकदेवस्य इदानीं शुकाचार्यः उवाच नमः परस्मै पुरुषाय भूयसे सदुद्भवस्थाननिरोधलीलया गृहीतशक्तित्रतयाय देहिनाम् अन्तर्ध्रुवाय अनुपलभ्यवर्त्मने भूयो नमः सद्वृदिनच्छिदे असताम् असम्भवाय अखिलसत्त्वमूर्तये पुंसां पुनः पारमहंस्य आश्रमे व्यवस्थितानाम् अनुपमृग्यदाशुषे इत्यादिकम् उक्तं। तदुक्तं किल? भूयो नमः सद्वृ न स्मरामि। पूर्वः श्लोकः तु उक्तः। एषः अभूत्। आमामाम् अभूत्। नमः सद्वृजनच्छिदे भूयो नमः वक्तव्यं वा? प्रायः चिन्तयामि। ब्रूमः अखिलसत्त्वमूर्तये भूयो नमः सद्वृदिनच्छिदे असताम् असम्भवाय अखिलसत्त्वमूर्तये। अखिलसत्त्वमूर्तये इत्यस्य अर्थः कः? पूर्णसाधुस्वभावरूपाय इत्यर्थः। पूर्णरूपेण साधुस्वभावः तस्मै। अनन्तरं निःशेषगुणपूर्णत्वात् सत्त्व इत्येव तं विदुः इति महासंहितायाम्। सत्त्वमूर्तये इति कुतः उच्यते इति चेत् निःशेषगुणपूर्णत्वात् अयं भगवान् हरिः श्रीकृष्णः सत्त्वः इति शास्त्रेषु व्याहृतो वर्तते। अत एव अखिलसत्त्वमूर्तये इति उक्तम्। अस्य अर्थः कः? अखिलसत्त्वमूर्तये इत्यस्य पूर्णसाधुस्वभावस्वरूपाय इत्यर्थः। निःशेषगुणपूर्णत्वाय इत्यपि अर्थः भवति। भक्तिपूर्वकं पुनः पुनः भगवन्नमनमेव विशेषः। इदानीम् अत्र किं क्रियते इति चेत् पुनः पुनः स्तोत्रं विधाय पुनः पुनः भगवन्नमनमेव अयं करोति। अयमेव विशेषः। पुनः पुनः यदि भगवतः नमनं क्रियते अस्माभिः अयमेव विशेषो भवति इति उच्यते। यतः कियद्वारं नमनं, कियद्वारम् इति नास्ति संख्या। पुनः पुनः भगवतः नमनं सर्वदा करणीयं। पुनः पुनः नमनमेव
अनेन किम् अस्माकं प्रयोजनं नाम तत्प्रीतिजनकम् सः अस्मासु प्रीतिं प्रयच्छति अस्माकम् उपरि अनुग्रहधारां सः वर्षति अतः अस्माभिः किं करणीयं किमपि दातव्यमिति न किन्तु यदि पुनः पुनः नमनं क्रियते तावता भगवान् अस्माकम् उपरि तुष्टो भवति अनुग्रहं विददाति अतः भगवतः अनुग्रहसम्पादनं दुष्यकं कदापि न भवति अत्यन्तं सुलभमेव इति वदति कथं केवलम् अस्माभिः भूयो भूयः यदि नमनं क्रियते तेन तुष्टः सन् अस्माकम् उपरि अनुग्रहवर्षधारां वर्षति इति उच्यते अत्र भूयो नमः सद्वृजनच्छिदे अनन्तरं भूयः सत्त्वमूर्तये अखिलं समग्रसत्त्वम् अर्थात् सत्त्वगुणः मूर्तिः देहः यस्य इति केचन व्याख्यानं कुर्वन्ति अखिलसत्त्वमूर्तये इत्यस्य केचन एवं वदन्ति समग्रसत्त्वं केवलं सत्त्वगुणः एव तस्य मूर्तिः तस्य देहः इति वर्णयन्ति तत् न भगवान् पुनः त्रिगुणवर्जितः सत्त्वगुणात्मकदेहोऽपि नास्ति रजोगुणतमोगुणात्मकदेहः भगवतः नास्त्येव सः त्रिगुणवर्जितः त्रिगुणानां प्रभावः अस्माकमुपरि वर्तते भगवदुपरि नास्ति योऽयं देहः अस्माभिः स्वीकृतो वर्तते अयं तु देहः त्रिगुणैः विनिर्मितः देहः भगवद्देहः भगवान् आचार्यः एवं वदति पूर्णसाधुस्वरूपाय इत्यर्थः साधुस्वभावाः अर्थात् साधुस्वभावाः नाम शुभधर्माः अखिलस्य इत्यस्य अर्थः अखिल पूर्ण साधुस्वभावाय इति उक्तम् सत्त्वम् इत्यस्य अर्थः पूर्ण इति एवञ्च मूर्तये इत्यस्य स्वरूपाय इत्यर्थः पूर्णत्वादेव निखिलगुणैः सह पूर्णः पूर्णत्वादेव मूले अखिल इति व्यर्थः तथापि पृथग्विशेषणसम्बोधान इति न्यायेन मूले सत्त्वशब्देन गुण अपरपर्यायस्य साधुभाव मात्रस्य ग्रहणम् इति अस्माभिः मन्तव्यं भवति केवलं कल्याणगुणाः एव भगवतः देहो भवति कल्याणगुणान् विहाय अन्ये केऽपि गुणाः भगवति न सन्ति तत्स्वरूपं भगवतः नास्त्येव इति दृढयितुं पुनः तत्र निशेष इत्यपि विशेषणं दत्तम् एवञ्च इदानीं श्लोकस्य अर्थः कः इति चेत् भूय भूयो नमः अर्थात् पुनः पुनः अस्माभिः नमनं क्रियते सज्जनानाम् अनिष्टनिवर्तकत्वादेव अयमेव नम्यः ये सज्जनाः सन्ति ये प्रार्थनां विधास्यन्ति ये पुनः पुनः नमनं प्रकुर्वन्ति तेषाम् अनिष्टं सः निवर्तयति अत एव स एव नम्यः यदि अस्माभिरुच्यते भूयो भूयो पुनः पुनः अस्माभिः नमः इति भगवन्तं प्रति ब्रूमः वयं कुतो सः नम्यः अन्ये देवाः सन्ति किल इति चेत् न स एव नम्यः तत्र नम्यत्वं वर्तते भगवति कुतः अस्माकं योऽयं क्लेशः प्रतिदिनम् अस्माभिरनुभूयते जीवने अस्मिन् भवे प्रपञ्चे संसारे तस्य निवर्तकः अन्यः
अन्यं निवर्तकं न पश्यामो वयं स एव अस्माकं कष्टं स एव निवारयति यतः अतः स एव नम्यः अतः तं उद्दिश्य अस्माभिः प्रतिदिनं नमनं क्रियते इति उच्यते। अतः स एव नम्यः सद्वृदिनच्छिदे इति उक्तम्। अतः अत एव उच्य भूयो नमः सद्वृदिनच्छिदे इति उक्तम्। सतां सज्जनानां यत् वृजिनं वर्तते पापं वर्तते तस्य छेदनं करोति अतः सद्वृजिनच्छिद् सः तस्मै सद्वृजिनच्छिदे अत एव सः नम्यः इति पूर्वत्र अन्वयः। एवञ्च नमनं प्रति किं कारणं सद्वृजिनच्छिदत्वं तस्मिन् वर्तते। अतः अन्येषां प्रति नमनं न क्रियते स एव विशेषरूपेण तत्रैव नमनं क्रियते। अनन्तरम् असताम् असम्भवाय इति पुनः उच्यते। अनन्तरं पुनः सज्जनानां वृजिनं पापं दुःखं वा तन्नाशकाय इत्यर्थः। ननु पापप्रेरकाणाम् असुराणां सत्त्वे पुनः पापोदयः अस्मासु भवत्येव। इदानीं पापं कुतः अस्मासु जायते? पापं कर्म वयं समाचरामः कुतः कुतः इति चेत् अस्माकं मनसि पापानां दुष्टानाम् असुराणां प्रवेशः भवति। ते किं कुर्वन्ति? अस्मासु दुःखं जनयन्ति, अस्मासु तमोगुणस्य अभिवृद्धिं कुर्वन्ति। अतः अस्माभिः किं क्रियते? पापम् आचर्यते। अत एव उच्यते इदानीं तादृश पापं यद्वर्तते तदपि नाशयति सद्वृदिनच्छिदे। अनन्तरम् असताम् असम्भवाय अस्माकं मनः प्रति असुराणां प्रवेशः यथा न भवेत् तथा करोति भगवान्। अतः असताम् असम्भवाय इत्युक्तम्। असताम् असुराणाम् असम्भवाय अनुद्भवकराय निर्मूलनकराय इत्यर्थः। अनन्तरम् एतत्करणे अस्य किं सामर्थ्यम् अस्ति वा? अस्माकं मनसः अन्तः प्रविश्य तत्र असताम् असुराणां प्रादुर्भावः यथा न भवेत् तथा कर्तुं किं भगवति सामर्थ्यम् अस्ति वा इति प्रश्ने आम् अस्ति। तदेव उक्तम् अखिल इति उक्तम्। अखिलसत्त्वमूर्तये इति उक्तम्। अखिलसत्त्वमूर्ते पूर्णसाधुस्वभावरूपाय सः न केवलम् अनिष्टनिवर्तकतया अयं नम्यः किन्तु परमपुरुषार्थरूप सायुज्य पदम् अपि अयं प्रयच्छति। एवं च सायुज्यपदप्रदत्वाच्च अयम् अस्माभिः नम्यो वर्तते। असुराणां नाशनमपि स एव करोति इति तदेव उक्तं। पुंसां पुनः पारमहंस्य आश्रमे व्यवस्थितानाम् अनुमृग्यदाशुषे इति उक्तम्। तदेव उच्यते। अर्थात् पुनः शब्दः अत्र समुच्चयार्थः। परमहंसः भगवान् तत्सम्बन्धिन्या आश्रमे व्यवस्थितानां विष्णुमुद्दिश्यैव ये कर्मनिरताः सन्ति कर्म कुर्वन्ति क्रियमाणाः स्वाश्रमधर्मवतां समस्तानां सज्जनानां सर्वदा भगवत्कर्मणि ये रताः सन्ति तेषाम् अनुमृग्यम् इत्यस्य तत्तद्योग्यतानुसारेण विचार्य यत् स्वरूपरूपं तत् दाशुषे। अर्थात् यत् स्वस्वरूपं सर्वेषां जीवानां यत् स्वरूपं वर्तते या च योग्यता वर्तते तादृशयोग्यतां
सः परिगणय्य तद्योग्यतां वीक्ष्य तद्दाशुषे स्वसायुज्यं सः ददाति। दाशुषे इत्यस्य अर्थः कः? दात्रे इत्यर्थः। सः स्वकीयं सायुज्यम् अस्माकं प्रददाति। केषां प्रददाति? ये तत्सम्बन्धिन्याश्रमे व्यवस्थितानां सायुज्यं सः प्रददाति। कः? परमहंसः। परमहंसः का? भगवान् एव परमहंसः। अतः तदेव उक्तं पुनः पुंसां पुनः पारमहंस्य आश्रमे। पारमहंस्यः आश्रमः, भगवान् परमहंसः, तत्सम्बन्धिनि आश्रमे। आश्रमो नाम इदानीम् आश्रमः नाम गृहस्थाश्रमः, ब्रह्मचर्याश्रमः इति आश्रमः अत्र नोच्यते। परमात्मसम्बन्धिनि आश्रमे समीचीनतया यः श्रमं करोति, प्रयत्नं करोति भक्तिं विधातुं, तस्य आश्रमः इत्युच्यते। न पुनः गृहस्थाश्रमः, वानप्रस्थाश्रमः, ब्रह्मचर्याश्रमः तन्नोक्तम्। परमहंसस्य आश्रमे इत्यस्य भगवान् एव परमहंसः, तत्सम्बन्धिनि आश्रमे, तत्सम्बन्धिनि कर्मणि इत्यर्थः। विशेष तत्सम्बन्धिनि कर्मणि अर्थात् स्वाश्रमधर्मवतां पुरुषाणां सः अनुमृग्यं तत्तद्योग्यतानुसारेण तद्दाशुषे सायुज्यदाशुषे इत्यर्थः। अनुमृग्य दाशुषे, दाशुषे नाम दात्रे। किं ददाति? तत्तद्योग्यतानुसारेण सायुज्य पदवीं सः प्रयच्छति। तादृशाय भगवते भूयो नमः इति उक्तम्। पुनः नमः। एवञ्च आकाङ्क्षाप्रकारः कथं? भूयो नमः। कस्मै नमः? कस्मै नमः? अनुमृग्य दाशुषे। केषाम् अनुमृग्य दाशुषे? व्यवस्थितानां। कस्मिन् व्यवस्थितानाम्? आश्रमे व्यवस्थितानां। कस्य आश्रमे? पारमहंसस्य आश्रमे व्यवस्थितानाम्। एवञ्च पारमहंसस्य आश्रमे व्यवस्थितानाम् अनुमृग्य दाशुषे भूयः नमः। केषाम् इत्यस्य पुंसां। पुंसां पुनः पारमहंस्य आश्रमे व्यवस्थितानां पुंसाम् अनुमृग्य दाशुषे भगवते हरये भूयो नमः। पुनः कीदृशाय? अखिलसत्त्वमूर्तये। पुनः कीदृशाय? सद्वृजिनच्छिदे। पुनः कीदृशाय? असताम् असम्भवाय। एवञ्च सद्वृजिनच्छिदे असताम् असम्भवाय अखिलसत्त्वमूर्तये पुंसां पुनः पारमहंस्य आश्रमे व्यवस्थितानाम् अनुमृग्य दाशुषे भगवते हरये श्रीकृष्णाय भूयः नमः। अर्थात् पुनः पुनः नमः इति अर्थः सम्पन्नः। त्रिविक्रमः ज्ञातं वा? आम् आचार्य प्रश्नः तत्र दाशुषे इत्युक्ते कश्चन वैदिकप्रयोगः वा? एवं दाशुषे दश्वास् प्रतिपादिकरूपं दश्वास् भवति वा? दाश्रुदाने इति धातुः। दाश्रुदाने इति धातुः। शब्दकोशः दर्शयति दाश्वास् प्रतिपादिकम्। इदानीं दाश्रुदाने इति धातुं पश्यतु। दश् दाने दाश्रुदाने। परन्तु क्रीडान्त अयं क्रीडान्तः कश्चन नहीं, दाशुषे इति एवं शब्दः चतुर्थी विभक्त्यन्तः। दशु
दाशुर्दाने इति धातुः Mhm. हा तदनन्तरं कः प्रत्ययः? दाशुष् इति भवति दाशुः दाशुः दाशुष् सः दाशुषा दाशुभ्यां दाशुभिः दाशुषे दाशुषा दाशुभ्यां दाशुभिः दाह दाशुषो दाशुषः हेदाह हेदाशुषो दाशुष शब्दः Dashush. Ah. दाशुष शब्दः Ага. दाह Вапух, दाशुषो вапух दाशुषः садриша, вапуше, вапух садриша वा? एवं एवं तद्वत् वपुः वपुषि वपुंषि इति परन्तु तद् नपुंसकलिङ्गे वर्तते अत्र हाँ, पुनः दाशुः शब्दः दाह द- दाशुषौ दाशुषः हेदाह हेदाशौ दाशः दाशं दाशौ दाशः दाशुषा दाशुभ्यां दाशुभिः दाशुषे हम्म। हम्म। परन्तु एतादृशं धातु प्रयोगः कुत्रापि नोपलभ्यते भगवान् वेदव्यासः एव सर्वं करोति भोः हरये नमः एवं किल स एव समर्थः स एव समर्थः अस्माभिरालोचयितुमपि न शक्यते परन्तु विरलः प्रयोगः एषः विरलप्रयोगः दाशृदाने इति धातुः दशुदाने वर्तते दाशति दाशति इत्यस्य प्रयच्छति इत्यर्थः हम्म। दशदाने एवं दाशति तदेव उक्तम् कश्चन कृदन्तमः दाश नमो नमस्तेऽस्तु ऋषभाय सत्वतां विदूरकाष्ठाय मुहुक्कुयोगिनां तद्वदतु शीघ्रं सः श्लोकः पूर्वश्लोकः पूर्वश्लोकः भूयो नमः सद्वृजनच्छिदे सदाम् अथं भवायाखिल सत्त्वमूर्तये पुंसां पुनः पारमहंस आश्रमे व्यवस्थितानाम् अनुमृत्य दाशुटे भूयो समीचीनम् अदृष्ट्वा वक्तुं शक्यते अदृष्ट्वा एवं भूयो नमः सा भूयो वृजन नमः साद्वृजिनाच्छिदे सताम् अहं भवाय सतं सतं भूयो नमः असतां सद्वृजिने वृजिनाच्छिदे सताम् असतां भवाय असम्भवाय सत्त्वमूर्तये किल पुनः सत्त्वमूर्तये पुनः पारमहंस्य आश्रमे व्यवस्थितम् व्यवस्थानम् अनुमृग्य दाशुषे इदानीं पद्मावती अपि वदति अहं न दृष्ट्वा वक्तुं न शक्नोमि। वदतु भूयो नमः सद्वृजनाच्छिदे सताम् असम्भवाय किल सत्त्वमूर्तये पुंसां पुनः पुनः पारमहंस पारमहंस्य आश्रमे आश्रये व्यवस्थितानम् अनुमृग्य दाशुषे। तत्र पुनः असताम् असम्भवाय इति पदच्छेदः तद् ज्ञातव्यं सताम् इति न भगवतः अतः सद्वृजनच्छिदे असताम् असम्भवाय अखिलसत्त्वमूर्तये पुनः पुंसां पुनः पारमहंस्य आश्रमे सः व्यवस्थितानाम् अनुमृग्य दाशुषे तस्मै हरये श्रीकृष्णाय नमः इति पदच्छेदः नमो नमस्तेऽस्तु वृषभाय सात्वतं विदूरकाष्ठाय मुहुः कुयोगिनां निरस्तसाम्यातिशयेन राधसा रंस्यते नमः पुनः नमः ननु एतादृशं पुरुषार्थं हरिः सर्वेषां किं प्रयच्छति वा सर्वान् प्रति
स्वसायुज्यं स्वस्वरूपं किं भगवान् सर्वेषां प्रति प्रयच्छति वा अनुमृग्यदाशुषे इति उक्तं ये योग्याः सन्ति तेषां कृते ते प्रयच्छतु नाम का हानिः सर्वेषां पुरुषाणां कृते स्वसायुज्यं प्रयच्छतु भगवान् यतः सामर्थ्यमस्ति एवं चेत् तथा कर्तुं शक्यते वा सामर्थ्यम् अस्ति इति कारणतः दातुं शक्यते वा नैव दास्यति इतः यतः इदानीं लोकेपि दानं कर्तुं समर्थाः सन्ति प्रयच्छति एवञ्च सामर्थ्यम् अस्ति चेदपि सर्वैः दातुं न शक्यते तद्वदेव भगवान् अपि इदानीं यद्यपि सामर्थ्यं वर्तते सः पुरुषार्थं हरिः सर्वेषां न प्रयच्छति कुतः न प्रयच्छति इति चेत् तदाशङ्कां परिहरन् पुनः उक्तं नमो नमस्ते ऋषभाय स्वचित्तसंस्थं सम्बोध्य इदानीं स्वचित्तसंस्थं भगवन्तं सम्बोध्य इदानीं प्रार्थनां करोति तुभ्यं नमः ते तुभ्यं नमः पञ्चरात्रोक्तविधिना हरिम् अर्चयन्तः सात्वताः तेषां वृषभाय श्रेष्ठाय इत्यर्थः अत्र कस्मै नमः नमो नमः ते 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 इत्यस्य तुभ्यम् इत्यर्थः तुभ्यं नमो नमः इति उक्तं कस्मै नमः सात्वतां वृषभाय सात्वतां नाम पञ्चरात्रोक्तविधिना हरिं ये अर्चयन्ति ते सात्विकाः इत्युच्यन्ते अतः पूजा यः क्रियते अस्माभिः तत्रापि कश्चन क्रमः वर्तते सर्वोत्तमत्वविज्ञानपूर्वकम् अस्माभिः सर्वदा अर्चनं करणीयम् तत् पञ्चरात्रे तदुक्तम् अतः पञ्चरात्रोक्तप्रकारेण ये प्रतिदिनं पूजां कुर्वन्ति तेषां वृषभाय इति उक्तम् सात्वतां तेषां वृषभाय इत्यस्य श्रेष्ठाय तिलकाय इत्यर्थः अनन्तरं पुनः कीदृशः कुयोगिनां विदूरकाष्ठाय सः कुयोगिनां कुत्सितः अर्थात् पञ्चरात्रागम असम्मतः कुत्सितः योगः मोक्षोपायः येषाम् अस्ति ते कुयोगिनः कुयोगिनः नाम पञ्चरात्रादि आगमम् अननुसृत्य स्वकीयपद्धत्या स्वेच्छानुसारेण ये पूजां विधास्यन्ति ते कुयोगिनः भवन्ति तदेव उक्तं कुयोगिनां विदूरकाष्ठाय इति उक्तं विदूरकाष्ठाय इत्यस्य विदूराकाष्ठा गतिः यस्य सः विदूरकाष्ठः तस्मै विदूरकाष्ठाय अर्थात् भगवता एव पञ्चरात्रागमः भगवता एव निर्मितो वर्तते तादृशस्वप्रणीतपञ्चरात्रागम विद्वेषिणाम् इत्यर्थः विद्वेषित्वात् स्वाधिष्ठित दिङ्मात्रज्ञानमपि तेषां न प्रयच्छति अतः कुयोगिनः तेषां विदूरकाष्ठाय
विदूरा काष्ठा काष्ठा इत्यस्य गतिः इत्यर्थः। गतिः इत्यस्य अर्थः कः? ज्ञानम् इत्यर्थः। एवञ्च कुयोगिनां विदूरकाष्ठाय ज्ञानं न प्रयच्छति तस्मै इत्यर्थः। एवञ्च कुयोगिनां मुहुः विदूरकाष्ठाय इति उक्तम्। नमो नमस्ते ऋषभाय सत्वतां विदूरकाष्ठाय मुहुः कुयोगिनाम्। अनन्तरं तेषां सात्वतां ऋषभः इत्यस्य अर्थः कः? ऋषभाय इति उक्तं किल, श्रेष्ठाय इति सामान्यरूपेण अर्थः, तिलकाय इति अर्थः उक्तः। ऋषभाय इत्यस्य योगेन कः अर्थः लभ्यते? ऋषम् इत्यस्य अस्माकं मते ज्ञानम् इत्यर्थः। ऋषं ज्ञानं भासयति दीपयति इति ऋषभः। अस्माकं मनसि यः ज्ञानं भासयति सः ऋषभो भवति। अतः ऋषभनामक भगवान् इति चतुर्थस्कन्धे अस्माभिरुच्यते किल, ऋषभनामक भगवान् आगतः इति भागवते। अनुष्ठेयः धर्मः कीदृशः भवति, सन्यासिनाम् आचरणं कथं भवेत् इत्यादि ऋषं ज्ञानं स्वयं अनुष्ठाय सः इत्यादि ज्ञानम् अस्माकं मनसि सः भासयति, अत एव सः ऋषभः इति उच्यते। अत एव उक्तं ऋषभाय इति उक्तम्। वृषं ज्ञानं भासयति दीपयति इति वृषभः। ज्ञानमुद्दिश्य मुक्तिं सः ददाति इत्यर्थः। तस्मै सः सत्वं तु शोभनत्वं स्यात् तद्युक्तः सत्वतामतः। अतः सात्वताम् इत्यस्य अर्थः कः? सत्वं नाम सत्वं तु शोभनत्वं स्यात्। सत्वं नाम शोभनत्वं। तद्युक्ताः सात्वताः, शोभनत्वयुक्ताः भक्तियुक्ताः सात्वताः इत्यर्थः। एवञ्च नमो नमस्ते ऋषभाय सत्वतां विदूरकाष्ठाय इति उक्तम्। तेषाम् अनुत्पन्नज्ञानानां तद्योग पुण्यवतां ज्ञानं ददाति इत्यर्थः। अनन्तरं किमुक्तं? यः परस्मै पुरुषाय इति प्रक्रान्तः ते यस्मै नमः। अनन्तरम् इदानीं कुयोगिनां विदूरकाष्ठाय इत्यर्थः अस्माभिरुक्तः। ये कुयोगिनः न वर्तन्ते, अन्यशास्त्रानुसारेण अन्यक्रममनुसृत्य देवपूजां ये विधास्यन्ति ते कुयोगिनः भवन्ति। तेषां विदूरकाष्ठाय, तेषां ज्ञानं यः न प्रयच्छति सः विदूरकाष्ठः। विदूरं ज्ञानं गतिः यस्य सः विदूरकाष्ठः तस्मै इति उक्तं। शास्त्रं कुत्सितः योगः अथवा एवं कुयोगिनः इत्यस्य एवमर्थः। सर्वदा ऐक्यध्यानशीलाः सन्ति ते कुयोगिनः भवन्ति। तेषां कुयोगिनाम् इत्यपि अर्थः वर्तते।
विदूरे काष्ठा परिपूर्ति अपरिच्छिन्नत्व लक्षण यस्य सः तस्मै अर्थात भगवदधिष्ठित दिङ्मात्रमपि न जानन्ति ये ते विदूर काष्ठाः इत्यपि अर्थः भवति तस्मै विदूर काष्ठाय विदूरं काष्ठा इत्यस्य तादृशः अर्थः इदानीं काष्ठा नाम परिपूर्तिः विदूरे परिपूर्तिः अर्थात अपरिच्छिन्नत्वं परिपूर्तिः परिपूर्णं विदूरे परिपूर्तिः इत्यस्य अपरिच्छिन्नत्वम् इत्यस्य अर्थः तादृशः अर्थात भगवदधिष्ठितम् अधिष्ठित दिङ्मात्रमपि न जानन्ति ये ते तस्मै विदूरकाष्ठाय यतः काष्ठा इत्यस्य अयमर्थो वर्तते दिशस्तु ककुभः काष्ठा आशाश्च हरितश्च ताः प्राच्यवाची प्रतीतश्च पूर्वदक्षिणपश्चिमाः काष्ठा इत्यस्य दिक् इत्यपि वर्तते दिश् एवम् न स्वप्रयोजनम् अपेक्ष्य ज्ञानादि दातृत्वं भगवतः वर्तते अनन्तरं भगवान् अस्माकं ज्ञानं प्रयच्छति अनन्तरं ज्ञानदानानन्तरं किं करोति अस्मद्योग्यतां स्वीकृत्य इति पूर्वमुक्तम् एवं दानेन भगवतः किं प्रयोजनम् इति चेत् तदुच्यते निरस्तसाम्याच्छेन राधसा स्वधामनि ब्रह्मणि रंस्यते पुनः तस्य निरस्तौ साम्य अतिशयौ भगवतः साम्यं कुत्रापि नास्ति भगवतोऽपि अतिशयितः पुरुषः कुत्रापि न लभ्यते एवञ्च निरस्तसाम्यातिशयः निरस्तौ साम्यातिशयो येन तत्साम्यम् अथवा अतिशयं स एव निरस्यति अतः निरस्तः येन तादृशः निरस्य साम्यातिशयेन राधसा नाम संसिद्ध्या राधसंसिद्धौ इति धातुः राधसा तृतीया विभक्ति राधः राधसी राधांसी इति भवति राधसा संसिद्धिः संसिद्ध्या सः स्वात्मनि ब्रह्मणि रंस्यते स्वात्मनि स्वयं प्रकाशे ब्रह्मणि इत्यस्य अर्थः कः अनवच्छिन्न चिदानन्दात्मक रसे बृहजीव जाति कमलासन शब्दराशिषु बृहन्तो ह्यस्मिन् गुणाः इति ब्रह्म इति उच्यते अन ब्रह्मणि इत्यस्य अनन्तगुणस्वरूपे स्वस्मिन्नेव सः रंस्यते अर्थात् किम् उक्तं भवति रंस्यते रममाणाय नमः इति अत्र अयं विशेषः रंस्यते इत्यस्य अर्थः कः नायं धातुः रंस्यन् रंस्यते चतुर्थी विभक्तिः कृदन्त अतएव उक्तं रंस्यते इत्यस्य रममाणाय इत्यर्थः न पुनः ब्रह्मणि रंस्यते स्वस्मिन्नेव अनन्तगुणपरिपूर्णे स्वस्मिन्नेव रंस्यन् रंस्यन् रंस्यन्तौ रंस्यन्तः रंस्यता रंसद्भ्यां रंस्यद्भिः रंस्यते रंस्यद्भ्यां रंसद्भ्यः इति चतुर्थी विभक्तिः
रंस्यते रममाणाय सदातनः अनुभवः अयम् इति अत्र रंस्यते इति धातुप्रयोगः यद्यपि रंस्यते इति वर्तते धातुरपि वर्तते परन्तु अत्र धातुप्रयोगः न कृतः किं शत्रुप्रत्ययान्तप्रयोगः कृतः कुतः शत्रुप्रत्ययप्रयोगे अस्माकम् एतत् ज्ञानं भवति किं ज्ञानं भवति सदा भगवान् स्वस्मिन्नेव रमणं करोति इति सूचयितुं शत्रुप्रत्ययान्तप्रयोगः कृतः अत एव रंस्यते इति उच्यते सदातनः अनुभवः अयं तस्य सर्वदा अयम् अनुभवो वर्तते भगवतः सर्वदा स्वस्मिन्नेव रमते सः अतः रंस्यते इति उक्तम् आचार्य परन्तु राम धातु आत्मनेपदी तर्हि शत्रु रूपं कथं भवितुं शक्यते रंस्यन् रंस्यन् रंस्यन्तौ रंस्यन्तः हे रंस्यन् हे रंस्यन्तौ रंस्यन्तः कर्मणि रंस्यन्तं रंस्यन्तौ रंस्यतः एवं कर्मणि कर्मणि या कर्मणि कर्मणि पुनः शत्रुप्रत्ययः तत्र रंस्य यक् यक् भवति रंस्य यस् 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 किन्तु कर्मणि शनच् प्रत्यय भवेत् न प्रायः शनच् प्रत्ययः स्यात् न स्पष्टम् इतोपि एवं रममाणाय इत्यर्थः चतुर्थी विभक्तिः अतः अनेन अवाप्तसमस्तकामतया स्वरमणत्वात् इति हेतुः अत्र प्रदर्शितो वर्तते अतः न प्रयत्यते अथवा अयोग्यानाम् अदाने किं कारणम् अयोग्यानाम् अदानेन किञ्चित् प्रयोजनं तस्य न भवति योग्यानां दानेन किञ्चित् प्रयोजनं न भवति सर्वदा स्वस्मिन् ब्रह्मणि सः रंस्यते अतः रंस्यते इति अत्र हेतुः उक्तः ये तस्मै पुरुषाय नमः इति अत्र उक्तम् एवञ्च नमो नमस्तेस्तु ऋषभाय रात्वतं ऋषभाय इत्यस्य अर्थमुक्तम् अत्यन्तं समीचीनं वर्तते भोः ऋषभाय इत्यस्य ऋषं ज्ञानं भासयति इति ऋषभः यतः अस्माभिः किमुच्यते ऋषभावतारः कुतः स्वीकृतः भगवता अयमेव ऋषभः जैनमतीयैः किम् उच्यते आद्यः ऋषभतीर्थङ्करः इति उच्यते इममेव पुरुषं स्वीकृत्य यतः किं कृतवान् अयं ऋषभः सर्वत्र अटित्वा ऋषं ज्ञानं भासयति ब्रह्मचारिणां धर्मः कः गृहस्थाश्रमिणां वानप्रस्थाश्रमिणां सन्यासाश्रमिणां कः धर्मः को आचारः कथमनुष्ठेयः इत्यादिकं स्वयं अनुष्ठीय सः सर्वं प्रदर्शितवान् अतः अस्माकं प्रति सः ऋषं ज्ञानं भासयति इति ऋषभः तस्मै ऋषभाय नमो नमस्ते ऋषभाय सत्वतं विदूरकाष्ठाय मुहुक्कुयोगिनं निरस्तसाम्यातिशयेन राधस स्वधामनि ब्रह्मणि रंस्यते नमः वदतु श्लोकं वदतु नमो नमस्ते वृषभाय सात्वतां विदूरकष्ठाय मुहुः विदूरकाष्ठाय काष्ठाय मुहुः कुयोगिनां निरस्तसंयातिशयेन राधसा स्वधामनि ब्रह्मणि रंस्यते नमः वदतु भवती नमो नमस्ते ऋषभाय सात्वतां
विदूरकाष्ठाय मुहुः कुयोगिनाम् निरस्तसाम्यातिशयेन राधसा स्वधामनि ब्रह्मणिरंस्यते नमः। हरये नमः। श्रीकृष्णार्पणमस्तु। हरये नमः। हरये नमः। हरये नमः।